rūpo vai viśva rūpa iti viśva rūpaha vai tvāṣṭraha tvāṣṭraḥ purohitaha purohito devānāha purohita iti puraha hitaha Suraṇām Suraṇām tasya tasya trīṇī trīṇī śīrṣāṇī śīrṣāṇyāsan āsan somapānam somapānakam surāpānam somapānamiti soma Surapanamannadanam Surapanamiti Surapanam Annadanagam Saha Annadanamityanna Adanam Sapratyaksham Pratyaksham Devebhyaha Pratyaksharite Prate Aksham Devebhyo Bhagam Bhagam Avadat Avadat Paroksham Paroksham Asurebhyaha Parokshamiti Paraha Aksham Asurebhyas Sarvasmai Sarvasmai Vai Vai Pratyaksham Pratyaksham Bhagam Pratyakshamite Prade Aksham Bhagam Vadanti Vadanti Yasmai Yasma Yeva Yeva Paraksham Paraksham Vadanti Parakshamite Paraha Aksham Vadanti Tasya Tasya Bhagaha Bhaga Uditaha Uditastasmat Tasmat Indraha Indra Vibhedra Vibhedi Drang Drang Vai Vai Rashtram Rashtram Vibhedi Parya Vartayati Parya Vartayati Di Parya Vartayati Di Pari Avartayati Tasya Tasya Vajram Vajram Adaya Adaya Shirshani Adaya Tya Adaya Chinate Chinadyate Somapanam Somapanamasete Somapanamiti Somapanam Aset Saha Kapinjalaha Kapinjalo Bhavad Bhavadyate Yat Surapanam Saha Surapanamiti Surapanam Sakalavinkaha Alavinkoyat Yadannadanam Annadanakam Saha Annadanamityanna Adanam Satittirihe Tiristasya Tasya Anjalina Anjalina Brahmahatya Brahmahatya Mupa Brahmahatya Midi Brahmahatya Mupa Rinhar Rinhatta Samvatsa
संवत्सरम् संवत्सरमभिभः संवत्सरमिति संवत्सरम् अभिभस्तम् तं भूतानि भूतान्यभि अभ्यक्रोशन् अक्रोशन् ब्रह्महन् ब्रह्महन्निति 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 सः ब्रह्महत्यायै तृतीयम् ब्रह्महत्याया इति ब्रह्महत्यायै तृतीयम् प्रति प्रतिगृहाः गृहाणेति साब्रवीत् अब्रवीत् वरम् वरम् वृणै वृणै खाता भविष्यन्ति परा भविष्यन्ति मन्ये परा भविष्यन्तेति परा भविष्यन्ते मन्ये ततः ततो मा परा परा भुवम् भुवमिति इति पुरा संवत्सरादिति संवत्सराद् अपि रोहात् रोहादिति अब्रवीत् अब्रवीत् तस्मात् तस्मात् पुरा पुरा संवत्सराद् संवत्सराद् पृथिव्यै संवत्सरादिति सं वत्सरात् पृथिव्यै खादम् खादमपि अपि रोहति रोहति वारे व्रतम् वारे व्रतगुं हि वारे व्रतमिति वारे व्रतम् यस्यै तृतीयम् तृतीयम् ब्रह्महत्यायै ब्रह्महत्यायै प्रति ब्रह्महत्याया इति ब्रह्महत्यायै हत्यगृह्णात् गृह्णात्तत् स्वकृतम् स्वकृतमिरिणम् स्वकृतमिति स्वकृतम् ऋणमभवत् अभवत्तस्मात् तस्मादाहिताग्निः आहिताग्निश्रद्धा देवः आहिताग्निरित्याहित अग्निः श्रद्धा देव स्वकृते श्रद्धा देव इति श्रद्धा देवः स्वकृत इरिणे स्वकृत इति स्वकृते इरिणेन नावस्येत् ब्रह्महत्यायै ब्रह्महत्यायै हि ब्रह्महत्याया इति ब्रह्महत्यायै एषः वर्णः वर्णः सः वनस्पती वनस्पतेनुपासीदत् असेदतस्यै अस्यै ब्रह्महत्यायै ब्रह्महत्यायै तृतीयम् ब्रह्महत्याया इति ब्रह्महत्यायै तृतीयम् प्रति प्रतिगृह्णीत गृह्णीतेति ते ब्रुवन् ब्रुवन् वरम् वरम् वृणामहै वृणामहै भृग्णात् भृग्णात् परा भविष्यन्ता
Parabhavishyanta manyamahe Parabhavishyanta iti parabhavishyanta manyamahe tataha Brahmahatyaya iti Brahmahatyayai Pratyagrandhan Saha Niryasaha Niryaso Bhavat Niryasa iti Nihi Yasaha Bhavat Tasma Brahmahatyayai he Brahmahatyaya iti Brahmahatyayai Yeshaha Yeshavarnaha Varnatho Atho Kalo Atho Ityatho Anyasya Anyasya Saha Sreshakum Sadam Sreshakum Sadam Upa Sreshakum Sadam Indistri Sreshakum Sadam Upa Sikate Aseda Dasyai Asyai Brahma Hatyayai Brahma Hatyayai Pratiyam Brahmahatyaya iti Brahmahatyayai Pratiyam prati Prati grinhita Grinhita iti Iditaha Abhruvan Abhruvan varam Varam ranamahai Ranamaha ritviyat Ritviyat praja Smaat, Smaat, Ritpiyat, Ritpiyat, Sri
सूर्यः सूर्यः प्रजा प्रजां विन्दन्ते प्रजामिति प्रजा विन्दन्ते कामं कामवाः विजनितो वारे व्रतम् यासां तृतीयम् तृतीयम् ब्रह्महत्यायै ब्रह्महत्यायै प्रति ब्रह्महत्याया इति ब्रह्महत्यायै प्रत्यगृह्णन् गृह्णन् सा मलवद्वासा अभवत् मलवद्वासा इति मलवत् वासा अभवत् तस्मात् तस्मान् मलवद्वाससा मलवद्वाससेति मलवत् ब्रह्महत्यायै ब्रह्महत्यायै वर्णम् वर्णम् प्रतिमुच्य प्रतिमुच्यास्ते प्रतिमुच्येति प्रतिमुच्यास्ते थो अभ्यञ्जनम् वाव अभ्यञ्जनमित्यभि अञ्जनम् वाव स्त्रियाः स्त्रियान्नम् अन्नमभ्यञ्जनम् अभ्यञ्जनमेव अभ्यञ्जनमित्यभि अञ्जनम् सेवनं प्रतिगृह्यम् प्रतिगृह्यम् कामम् प्रतिगृह्यमिति प्रति गृह्यम् काममन्यत् अन्यदिति यां मलवद्वाससम् मलवद्वाससम् सम्भवन्ति मलवद्वाससमिति मलवते वाससम् सम्भवन्ति यः सम्भवन्तीति सम्भवन्ति यस्ततः तो जायते जायते सः अभिषस्तः अभिषस्तो या अभिषस्त इत्यभिषस्तः यामरण्ये अरण्ये तस्यै क्रेतमुखे अपगल्भो या अपगल्भ इत्यपगल्भः स्नाति स्नाति तस्याः स्या अप्सु अप्सु मारुकः अप्सित्यप्सु मारुको या अभ्यङ्गयेत्यभि अन्ते तस्यै दुश्चर्मा दुश्चर्माया दुश्चर्म
Yeah,
yate avartayattate vritrasya vritrasya vritratvam vritratvayate vritratvamiti vritratvam yadabravit abravit svaha तस्मै वज्रम् वज्रकं सिक्त्वा प्रायच्छते यच्छते तेन वेदेन जहि जहीति तेन नाभि अभ्यायत आयततौ गावब्रोता एकादशकपालं पूर्णमासे एकादशकपालमित्येकादश कपालं पूर्णमासे पूर्णमास इति पूर्णमासे प्रायच्छते यच्छत्तौ तावभ्रोता भ्रोतामभि अभिसन्दष्टौ
शक्नुवः शक्नुव ऐतुम् ऐतुमिति ऐतुमित्या केतुम् इति सः इन्द्रः इन्द्र आत्मनः आत्मनः शीतरुरौ शीतरुरवजनयत् शीतरुरामिति शीतरुरौ जनयत्तते शीतरुरयोः दक्षक्रतु इति दक्षक्रतु इति प्राणापानौ प्राणापानावेव प्राणापानामिति प्राणापानौ एवात्मन् आत्मन् धत्ते धत्ते सर्वं सर्वमायुः कान्दाय कल्याण निधये निधये
हरिः ॐ।